नमस्कारम्। सिङ्गापुरस्य संस्कृतभारत्या समायोज्यमाने अस्मिन् संस्कृतसप्ताहे सिङ्गापुरसङ्गमाय भागग्रहणाय अवसरः प्रदत्तः। एतदर्थम् अहं सन्ध्या सिंह अतितरां कृतज्ञतां ज्ञापयामि। आदौ तावत् सिङ्गापुर संगम पक्षतः आराधना झा श्रीवास्तव वर्या गोस्वामी तुलसीदास विरचितं रुद्राष्टकं स्वरबद्धं विधाय प्रस्तौति। नमस्कार, मैं आराधना झा श्रीवास्तव संगम सिंगापुर हिंदी संस्था और सिंगापुर संगम हिंदी पत्रिका की ओर से संस्कृत भारती को इस आयोजन के लिए बहुत बहुत शुभकामनाएं दे रही हूँ। नमामि शमिशान निर्वाण रूपम विभुं व्यापकं ब्रह्मवेद स्वरूपम् निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम् निराकारमोङ्कार मूलं तुरीयं गिराज्ञानगोतीतमीशं गिरीशम् करालं महाकालकालं कृपालं गुणागार संसार पारं नतोऽहम् तुषाराद्रिसङ्काशगौरं गभीरं मनोभूतकोटिप्रभाश्रीशरीरम् स्फुरन्मौलिकल्लोलनीचारुगङ्गा लसद्बालबालेन्दुकण्ठे भुजङ्गा चलत्कुण्डलं भ्रू सुनेत्रं विशालं प्रसन्नाननं नीलकण्ठं दयालम् मृगाधीशचर्माम्बरं मुण्डमालं प्रियं शङ्करं सर्वनाथं भजामि प्रचण्डं प्रकृष्टं प्रगल्भं परेशम् अखण्डम् अजं भानुकोटिप्रकाशम् त्रयः शूलनिर्मूलनं शूलपाणिं भजेऽहं भवानीपतिभावगम्यम् कलातीतकल्याण कल्पान्तकारी सदा सज्जनानन्ददाता पुरारी चिदानन्द सन्दोहमोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी न यावत् उमानाथ पादारविन्दं भजन्ति लोके परे वा नराणाम् न तावत् सुखं शान्ति सन्तापनाशम् प्रसीद प्रभो सर्वभूताधिवासम् न जानामि योगं जपं नैव पूजां नतोऽहं सदा सर्वदा शम्भुतुभ्यं जराजन्म दुःखोऽघतात्तप्यमानम्
प्रभो पाहि आपन्नमामीश शम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरतोषये, ये पठन्ति नरा भक्त्या तेषां शम्भुः प्रसीदति। इति श्री गोस्वामी तुलसीदास कृतं श्री रुद्राष्टकं सम्पूर्णम्। धन्यवाद। अथ वयं सुप्रथित संस्कृत विदुषां प्राध्यापकानाम् अनुवादकानाम् आचार्य राधा वल्लभ त्रिपाठिनां स्वागतं कुर्मः। एते महोदया राष्ट्रीय संस्कृत संस्थानस्य पूर्वकुलपतयः सन्ति। नाट्यशास्त्रे साहित्यशास्त्रे च स्वकीय मौलिक योगदानस्य कृते एते सुविदिताः सन्ति। एतैः 70-शतं पुस्तकानि 30-उत्तर-200 शोधपत्राणि च प्रणीतानि। एतैः 30 संस्कृतनाटकानां हिंदी भाषायाम् अनुवादः कृतः। संस्कृते हिन्द्या च मौलिक साहित्य सर्जनाय अपि त्रिपाठी महाभागाः प्रसिद्धाः सन्ति। उभयोरपि भाषयोः एतैः नैके उपन्यासाः, कथासङ्ग्रहाः, नाटकानि, निबन्धाश्च प्रणीताः। एते महोदया 30-अधिके राष्ट्रीय अन्ताराष्ट्रीयश्च पुरस्कारैः सम्मानिताः सन्ति। सिङ्गापुर संगमस्य विशेषम् आग्रहं स्वीकृत्य आचार्य राधा वल्लभ त्रिपाठिनः सिङ्गापुरे आयोज्यमानस्य संस्कृत सप्ताहस्य कृते समयं दत्तवन्तः। एते संस्कृत महाकाव्यानां परम्परा इति विषयमधिकृत्य व्याख्यानां करिष्यन्ति। वयम् एतेषाम् अत्यन्तं हृदयेन कृतज्ञाः स्मः। नमो नमः। सिंगापुर देशवासिनां वा सर्वेषां प्रवासी भारतीयानां च अहं सादरम् अभिनन्दनं करोमि। येषाम् उपक्रमः अयं संस्कृतमहोत्सवः समायोज्यते। अत्यन्तम् उत्साहेन निष्ठया संस्कृतस्य समाराधकैः अयम् उत्सवः समायोज्यते। सर्वथा मम वर्धापनानि सन्तु। अस्मिन् अवसरे मया संस्कृतमहाकाव्यानां परिचयः इति विषयम् अवलम्ब्य किञ्चित् वक्तव्यम्। महान् अयं विषयः वर्तते। प्रायशः 500 वर्षाणाम् अवधौ संस्कृतमहाकाव्यानाम् इतिहासः प्रसृतः वर्तते। मोर देन 5000 years। तत्र सहस्रशो महाकाव्यानि लिखितानि। यदि अहं केवलं तेषां नामानि गणयामि तर्हि केवलं नामगणनायामेव होरापर्यन्तः कालः व्यतीतः स्यात्। अतएव संक्षिप्य प्रमुखानां महाकाव्यानां परिचयः मया प्रस्तूयते। आदौ तावत् रामायणं महाभारतं च। एते द्वे महाकाव्ये आर्षमहाकाव्ये इति व्यपदिश्येते, कथ्येते वा। ऋषिणा प्रणीतं काव्यम् आर्षं काव्यम्। एतयोः काव्ययोः प्रणेतारौ ऋषि आस्ताम्। सामान्याः कवयः एतेषां प्रणेतारः न सन्ति। सामान्य कविना रामायणं न लिखितं, महाभारतं न लिखितं, ऋषिणा प्रणीतम्। अतएव ऋषिकविः इति काचन महती कोटिर्वर्तते। सर्वे कवयः ऋषयो न भवन्ति। केचन कवयः स्वप्रतिभया काव्यरचना काले ऋषिपदं प्राप्नुवन्ति, किन्तु सर्वे स्वभावतः ऋषयो न भवन्ति। एतयोः महाकाव्यो ये
कवयः सन्ति, भगवान् वाल्मीकि व्यासो वा, एतौ द्वौ अपि ऋषि वर्तेते। अतएव अत्र किमपि वैशिष्ट्यं वर्तते रामायणे महाभारते च। समग्रस्य भारतदेशस्य भूतं भविष्यं वर्तमानं च अत्र कीर्तितं। भारतीया संस्कृतिः अत्यन्तमेव समुज्ज्वलरूपेण अत्र प्रदर्शिता वर्तते। अतएव युगयुगेभ्यः प्रेरणास्पदं वर्तते वाल्मीकेः रामायणं। रामस्य चरितं तेन तथा तत्र उपनिबद्धं यत् अस्माकं भारतीयानां कृते आदर्शभूतं वर्तते। मर्यादा पुरुषोत्तमरूपेण तेन तथा रामस्य चरितं वर्णितं। तथैव सीतायाः तादृशं चरित्रं वाल्मीकिना रामायणे निरूपितं, येन सर्वे वयम् उपजीवामः, प्रेरणां प्राप्नुमः। महाभारतं तत्र भगवता व्यासेन कौरवाणां पाण्डवानां च महायुद्धं वर्णितं, किन्तु वीररसप्रधानं महाकाव्यम् एतन्नास्ति। वीररसः तत्र बहुधा वर्तते, रौद्ररसोऽपि वर्तते युद्धस्य वर्णनेषु, किन्तु शान्तरसे पर्यवसानं भवति। युद्धं भयावहं भवति, युद्धेन सर्वनाशः जायते, अतएव युद्धं न करणीयम् इति प्रेरणा तत्र महाभारतं भारतीयानां कृते ददाति। विश्वस्य कृतेपि इयं प्रेरणा तत्र सन्निहिता वर्तते। अतएव शान्तेः सन्देशः। श्रीकृष्णः तत्र शान्तिसन्देशवाहकः चित्रितः वर्तते। सनातनतत्त्वरूपेण श्रीकृष्णस्य तत्र स्वरूपं भव्यं वर्णितं वर्तते। एतादृशं महाकाव्यं विश्वस्य बृहत्तमं महाकाव्यं, द लार्जेस्ट एपिक पोयम इन द वर्ल्ड लाइब्रेरी, एतादृशं महाकाव्यं महाभारतं वर्तते। 1,00,000 श्लोकाः तत्र सन्ति। रामायणे 24,000 श्लोकाः, 24,000 श्लोकाः तत्र सन्ति। ते बृहत्तमे महाकाव्ये अस्माकं भारतीयसाहित्यस्य स्तः समग्रं भारतीयसाहित्यं, भारतस्य यद्यत् साहित्यं वर्तते तत्सर्वं रामायणेन वा महाभारतेन वा प्रेरितं वर्तते इति अत्र विस्तारस्य अवसरः नास्ति। कथं न केवलं संस्कृतस्य महाकवयः, अन्यासां भाषाणामपि महाकवयः रामायणेन महाभारतेन वा प्रेरिताः इति विस्तरेण विवेचनं कर्तुं शक्यते। किन्तु तत् परिहृत्य रामायणानन्तरं महाभारतानन्तरं पाणिनिना जाम्बवती जयः पाताल विजयो वा इति महाकाव्यं प्रणीतम् आसीत्। तत् महाकाव्यं नैव प्राप्यते। पाणिनेः समयः 500 ईसातः पूर्वं, 5th century BC इति तस्य समयः कैश्चित् विद्वद्भिः मन्यते। अन्येषां मतेन 700 वर्षाणि ईसा पूर्वं, 7th century BC इति तस्य समयः मन्यते। तस्य महाकाव्यं नैव प्राप्यते। केचन श्लोकाः पाणिनिना विरचिताः सुभाषितसङ्ग्रहेषु प्राप्यन्ते। तेन ज्ञायते यदसौ यथा महान् वैयाकरणः विश्वस्य सर्वोत्तमं वैज्ञानिकं व्याकरणं तेन प्रणीतं। तस्य मस्तिष्कं कंप्यूटर सदृशं, संगणक सदृशं तस्य मानसम् आसीत् इति आधुनिकाः अपि गवेषकाः वैज्ञानिकाः मन्यन्ते, स्वीकुर्वन्ति। सः पाणिनिः महाकविरपि आसीत्, किन्तु दुर्भाग्यवशात् तस्य महाकाव्यं नैव प्राप्यते। पाणिनेरनन्तरं वररुचिः कात्यायनो वा, असौ अपि महान् वैयाकरणः आसीत्। पाणिनिः कात्यायनो वररुचिर्वा पतञ्जलि इति व्याकरणशास्त्रपरम्परायां मुनित्रयी कथ्यते। एते त्रयः मुनयः व्याकरणशास्त्रपरम्परायाः सन्ति। पाणिनिरपि महाकविर्वर्तते, वररुचिः कात्यायनोऽपि महाकविर्वर्तते। तस्य स्वर्गारोहणं नाम महाकाव्यम् आसीत्, तदपि महाकाव्यं नैव उपलभ्यते। यावन्ति महाकाव्यानि संस्कृते उपलभ्यन्ते तेषामपि संख्या सहस्रशो वर्तते, किन्तु यावन्ति महाकाव्यानि विलुप्तानि तेषां संख्या ततोपि अधिकतरं स्यात्। यतोहि अस्माकं प्रचुरं साहित्यं नष्टं जातं। क्वचित् ये आक्रान्तारः आसन् तैः ग्रन्थागाराः अस्माकं दाहिताः
कालकवलितमपि बहु साहित्यं जातं। तो बहुसंख्यं अस्माकं महाकाव्यानि नष्टानि सन्ति। पाणिनेय महाकाव्यं नैव लभ्यते, वररुचेः महाकाव्यं नैव लभ्यते। पाणिनेरनन्तरं वररुचेरनन्तरं महाकविः कालिदासः प्रादुर्भूतः। प्रथमशतकम् ईसा पूर्वं, फर्स्ट सेंचुरी BC इति अस्मन् मतेन तस्य समयः वर्तते। विक्रमादित्यः तत्र विक्रम संवत् प्रवर्तकः उज्जयिन्यां शास्ति स्म, शासनं करोति स्म। तस्य समये कालिदासः प्रादुर्भूतः। तेन 7 काव्यानि विरचितानि, 3 नाटकानि रूपकाणि वा, 2 खण्डकाव्ये, 2 महाकाव्ये च। महाकाव्येषु रघुवंशः कुमारसम्भवं च इति 2 महाकाव्ये कालिदासस्य वर्तेते। कुमारसम्भवे भगवत्याः पार्वत्याः चरित्रम् अत्यन्तमेव प्रेरणास्पदं चरित्रं कालिदासेन वर्णितम्। नायिका प्रधानम् इदं महाकाव्यं वर्तते। इदं प्रथमतया नायिका प्रधानस्य महाकाव्यस्य सृष्टिः कालिदासेन कृता। वस्तुतः कालिदासेन यद्यत् कृतं तत्र सर्वस्मिन् नवीनता वर्तते। कालिदासः संस्कृत साहित्योपवने वसन्तस्य अग्रदूतः वर्तते। नवीनं तेन सर्वथा संस्कृत साहित्यस्य समग्रं परिदृश्यं विहितम्। अतएव स्त्रीणां कृते, भारतीय नारीणां कृते अत्यन्तं प्रेरणास्पदं चरित्रं कालिदासेन पार्वत्याः अत्र चित्रितं वर्तते। पार्वत्याः जन्म हिमालयस्य कन्या सा वर्तते। आदौ हिमालयस्य वर्णनं प्रथमे सर्गे कालिदासेन अत्र विहितम्। 8 सर्गाः अत्र सन्ति। महाकाव्यानां विभाजनं सर्गेषु भवति। यथा चैप्टर्स् अध्यायाः भवन्ति ग्रन्थे, तथैव महाकाव्ये सर्गाः भवन्ति। रामायणस्य विभाजनं तु काण्डेषु जातं, महाभारतस्य विभाजनं पर्वसु जातं। तत्र 18 पर्वाणि सन्ति, किन्तु तदनन्तरं प्रायशः महाकाव्यानां विभाजनं सर्गेषु भवति। कुमारसम्भवे 8 सर्गाः सन्ति, 8 सर्गाः सन्ति। प्रथमे सर्गे हिमालयस्य अत्यन्तमेव भव्यं रमणीयं च वर्णनं विहितम्। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधिवगाह्य स्थितः पृथिव्या इव मानदण्डः। पृथिव्याः मानदण्डसदृशः, मेजरिंग पैरामीटर सदृशः हिमालयः समग्रामपि धरतीं मातुं शक्यते, मापयितुं शक्यते। एतावद् उत्तुङ्गः हिमालयः राराजते। उत्तरस्यां दिशि देवतात्मा, देवस्वरूपः, पूज्यः एतादृशः हिमालयः पर्वतः उत्तरस्यां दिशि वर्तते। पूर्वापरौ तोयनिधि वगाह्य, पूर्वस्यां दिशि सागरः वर्तते, पश्चिमायां दिशि सागरः वर्तते। तो पूर्वतः पश्चिम दिग् यावत् प्रसारः हिमालयस्य एतादृशः उत्तरदिशि वर्तते। एतावान् विस्तीर्णः असौ वर्तते हिमालयः पर्वतः। तत्र के वनचराः सन्ति, कथं भागीरथी तत्र प्रवहति। भागीरथी निर्झरसीकराणाम् ओढामुः कम्पितदेवदारुः यद्वायुरन्विष्टमृगैः किरातैः रासेव्यते भिन्नशिखण्डिवरः। भागीरथी तत्र निस्सरति हिमालयात्। तो तस्याः लहरी स्पृष्ट्वा यः पवनः प्रवहति, तस्य प्रवाहेण देवदारूणां शाखाः कम्पन्ते। शिखण्डिनां मयूराणां च बर्हाणि विभिन्नानि भवन्ति, मयूरपिच्छानि तत्र भिन्नानि भवन्ति इति। एतादृशानि प्रकृतेः अत्यन्तमेव निसर्गस्य अत्यन्तमेव रमणीयं चित्रं हिमालयस्य तत्र परिसरं वर्णयता महाकविना कालिदासेन अत्र उपस्थापितं वर्तते। अस्मिन् हिमालयो नाम राजा शास्ति, तस्य भार्या मैना वर्तते। अनयोः दम्पत्योः पार्वती नाम कन्या उत्पन्ना। पार्वत्याः जन्म, तस्याः बाल्यक्रीडा, तस्याः बाल्यावस्था, अस्याः अत्यन्तमेव स्वाभाविकं मनोहारि वर्णनं कालिदासेन अत्र विहितम्। अनन्तरं यौवनदशाम् असौ पार्वती प्राप्तवती। उन्मीलितं तूलिकयेव चित्रं सूर्यांशुभिर्भिन्नमिवारविन्दं बभूव तस्याश्चतुरस्रशोभि वपुर्विभक्तं नवयौवनेन।
यथा स्केच चित्रम तूलिकया वर्ण संयोजनेन उन्मीलितं जायते, रेखाचित्रे यदि वर्णानां रंगानां संयोजनं विहिते तत् कथं प्रस्फुटितं उन्मीलितं भवति रेखाचित्रं वर्णानां विन्यासेन, तादृशमेव पार्वत्याः शरीरं रेखाचित्र सदृशं बाल्यदशायाम् आसीत्। यौवने समुपागते तत् वर्णसंयोजनेन उन्मीलितं चित्रमिव उन्मीलितं सञ्जातम् इति उपमा अत्र प्रदत्ता। कालिदासस्य उपमा अत्यन्तमेव विख्याताः सन्ति। पार्वत्याः स्मितं मुस्कान् स्माइल अत्र वर्णितं। पुष्पं प्रवालोपहितं यदि स्यात् मुक्ता फलं वा स्फुटविद्रुमस्थम् ततोऽनुकुर्यात् विशदस्य तस्यास् ताम्रोष्ठपर्यस्तरुचः स्मितस्य। यदि पुष्पं प्रवालमणौ मूंगा प्रवालमणौ यदि स्थाप्येत, मुक्ताफलं विद्रुममणौ यदि स्थाप्येत, तादृशी आभा यदा प्रस्फुटति सा आभा कदाचित् पार्वत्याः स्मितस्य अनुकरणं कुर्यात् इति एतादृशी कल्पना उत्प्रेक्षा अत्र विहिता वर्तते। इयं पार्वती न केवलम् असाधारण रूपवती वर्तते किन्तु अत्यन्तमेव पुण्यं तस्याः चरित्रं वर्तते। सा शङ्करस्य प्राप्तये तपश्चर्यां करोति। सा प्रतिदिनं शङ्करस्य आराधनाय गच्छति, पूजायै गच्छति। सा चिन्तयति यत् मम पूजया सन्तुष्टः भगवान् शङ्करः मां वधूरूपेण स्वीकरिष्यति, किन्तु सा पश्यति यत् देवैः प्रेषितः कामदेवः शङ्करेण भस्मसात् विहितः। क्रोधं प्रभो संहर संहरेति यावत् गिराखे मरुतां चरन्ति तावत् स वह्निर्भवनेत्र जन्मा भस्मावशेषं मदनं चकार। देवैः कामदेवः प्रेषितः शङ्करस्य समाधिभङ्गाय। देवाः चिन्तयन्ति स्म यद् शङ्करस्य समाधिभङ्गः यदि भवति असौ पार्वतीं परिणयति, पार्वत्या सह विवाहं करोति। अनयोः पार्वती शङ्करयोः यः पुत्रः प्रादुर्भविष्यति स अस्माकं सेनापतिर्भविष्यति, स तारकासुरं पराजयिष्यति, तारकासुरस्य वधम् असौ करिष्यति इति चिन्तयित्वा देवाः कामदेवं प्रेषितवन्तः शङ्करस्य समाधिभङ्गाय। किन्तु शङ्करेण दृष्टं यत् कामदेवः शरसन्धानं करोति। यावत् देवाः आकाशात् चीत्कुर्वन्ति यत् प्रभो क्रोधः संवरणीयः, तावता एव कालेन शङ्करस्य तृतीयनेत्रात् प्रस्फुटितः वह्निः कामदेवं भस्मावशेषं चकार। एतादृशम् अद्भुतं वर्णनं कृतं। तत्र कालांशः कियन् लघु। देवाः चीत्कारम् अपि कर्तुं नैव प्राभवन्। तेषां मुखात् कण्ठात् प्रभो क्रोधः संवरणीय इति ध्वनिरपि न निर्गतः। ततः प्रागेव शङ्करस्य तृतीयनेत्रात् स्फुटितः वह्निः कामदेवं भस्मसात् अकरोत्। पार्वत्या दृष्टं, साक्षात् दृष्टं तया यत् मम समक्षमेव शङ्करेण कामदेवः भस्मसात् कृतः। अतएव रूपेण लीलया शारीरिकसौन्दर्येण शङ्करस्य प्राप्तिर्न भवति। पावनहृदयेन तपश्चर्यया सह प्राप्तुं शक्यते इति पार्वती तदानीम् अनुभूतवती। अनन्तरं कठिनां तपश्चर्याम् असौ कृतवती। पञ्चमे सर्गे यादृशं पार्वत्याः तपश्चर्यायाः वर्णनं कालिदासेन कृतं तद् अद्भुतं वर्तते। कठिना तपश्चर्या, उपवासं करोति, भोजनं त्यक्तवती, केवलं पर्णान् भक्षयति। वृक्षाणां ये पर्णाः सन्ति, लीव्स्, तान् भक्षयति। अनन्तरं तेषामपि सेवनम् असौ त्यक्तवती। तदानीं तस्याः नाम अपर्णा इति सञ्जातं। पर्णमपि नैव अत्ति, पर्णमपि नैव अश्नाति, खादति वा, तादृशी अपर्णा सा सञ्जाता। अनन्तरं पार्वत्याः भावपरीक्षायै शङ्करः वटुवेषं धृत्वा तस्याः समक्षं प्रादुर्भवति। अत्यन्तमेव रोचकः संवादः ब्रह्मचारी वटोः पार्वत्या सह वर्तते। असौ शङ्करस्य निन्दां करोति। भगवान् शङ्करः साक्षात् शङ्करयो वटुरूपं धृत्वा पार्वत्या समक्षं शङ्करस्य निन्दां करोति। पार्वती अत्यन्तमेव कुपिता, कथयति यत् इतः
भवान् अपसरतु अथवा अहमेव गमिष्यामि। तदानीं शङ्करः स्वकीयं रूपम् आस्थाय तस्याः हस्तं जग्राह। अहं प्रसन्नोऽस्मि, अद्य प्रभृति तव तपश्चर्यया अहं प्रसन्नः, तव अहं दासः सञ्जातः इति। भक्तानां दासः भगवान् सञ्जायते इति तपसा भगवान् अपि जेतुं शक्यते। काचन स्त्री अपि स्वतपश्चर्यया ईश्वरं प्राप्तुं शक्नोति इति नायिकायाः चरित्रं वर्णयता कालिदासेन तत्र स्त्रीणां कृते इयं प्रेरणा तत्र प्रदत्ता वर्तते। एतादृशं महाकाव्यं कुमारसम्भवं महाकाव्यं वर्तते। द्वितीयं महाकाव्यं कालिदासस्य रघुवंश महाकाव्यं वर्तते। एतदपि महाकाव्यं विलक्षणं महाकाव्यं वर्तते। अत्र कश्चन एकः नायकः नास्ति, बहवः नायकाः अत्र सन्ति। समग्रस्य रघुवंशस्य नायकानां नाना चरित्राणि अत्र गैलेक्सी ऑफ कैरेक्टर्स अत्र स्थापितानि वर्णितानि। दिलीपात् अग्निवर्णं यावत् बहवः राजानः रघुवंशे प्रादुर्बभूव। तो एकस्य वंशस्य उत्थानं पतनं, वंशस्य उत्थानं कथं भवति, वंशस्य पतनं कथं भवति इति कालिदासेन अत्र प्रदर्शितं। ये राजानः चारित्र्येण उत्कृष्टाः सन्ति, ये प्रजापालकाः सन्ति, तेषां चरित्रेण वंशस्य उत्थानं भवति। ये कामुकाः भोगलिप्सवः सन्ति, व्यभिचारिणः सन्ति, एतादृशानां राज्ञां कर्मभिः वंशस्य पतनं भवति इति कालिदासेन अत्र प्रदर्शितम्। अग्निवर्णस्य चरित्रं तादृशं वर्णितम्। अन्तिमे 29तमे 19th कैंटो 29तमे सर्गे यद् असौ तादृशा भोगलिप्सु आसीत्, यद् राजयक्ष्म रोगेण आक्रान्ता मृतः असौ। किन्तु अग्निवर्णस्य मरणानन्तरं तस्य राज्ञी राज्यम् अकरोत्, स्त्री राज्यं करोति इत्यपि कालिदासेन तत्र राज्ञी राज्यं विधिवदशिषत् भर्तुरव्या हताज्ञा। अग्निवर्णस्तु मृतः, भोगलिप्सया असौ मृतः, किन्तु तस्य या महिषी पट्टमहिषी राज्ञी आसीत् सा शासनं करोति। अतः वंशस्य नाशः न भवति, तत्र नैरन्तर्यं भवति इति कालिदासः प्रदर्शयति। अत्र दिलीपस्य चरित्रं रघो महच्चरित्रं वर्तते। रामस्य चरित्रं समग्रमपि रामायणम् एकशात् सर्गादारभ्य 15 सर्गं यावत् कालिदासेन अत्र प्रस्तुतं। समग्रस्य भारतस्य वर्णनम् अत्यन्तमेव भव्यं वर्णनं भारतदेशस्य कालिदासेन अत्र विहितं। रघो दिग्विजय प्रसंगे 4थे सर्गे केरलात् काश्मीरं यावत् कामरूपात् गौडदेशं यावत् समग्रस्य भारतस्य भव्या छविः अत्र वर्णिता। अतएव कालिदासः अस्माकं राष्ट्रकविः कीर्तितः। पुष्पक विमानात् यदा रामः रावणविजयानन्तरम् अयोध्यां परावर्तते, रिटर्न्स, तदा पुष्पक विमानात् समग्रा धरित्री कथं प्रतीयते इति एकस्य दृश्यस्य वर्णनं कालिदासेन अत्यन्तमेव रमणीयं तत्र विहितं। काचन महती काव्यकला कालिदासस्य परिकल्पना तादृशी तत्र वर्तते, यदसौ बहूनां कवीनां समग्रायाः कविपरम्परायाः प्रेरकः सञ्जातः। अतएव कविकुल गुरुः इति असौ कथ्यते। अस्मिन् रघुवंश महाकाव्ये अजस्य चरित्रं वर्णितं। प्रेम कीदृशं भवति, अजस्य इन्दुमत्या सह प्रेम, अद्भुतं प्रेम अनयोः दम्पत्योः आसीत्। इन्दुमत्याः स्वयंवरः वर्णितः। इन्दुमती केवलम् अजं कामयते। भवः समग्रायाः धरित्र्याः राजानः तत्र आगच्छन्ति। तत्रापि कालिदासेन इन्दुमती स्वयंवर प्रसंगे समग्रस्य भारतदेशस्य ये नानावंशगताः राजानः सन्ति तेषां वर्णनं कृतम्। अनन्तरम् इन्दुमती अजस्य कंठे मालां तत्र स्थापयति, मालां परिदधाति। अजस्य विवाहः इन्दुमत्या सञ्जायते, किन्तु इन्दुमती दुर्भाग्यवशात् दिवंगता भवति। अजः तादृशं विलपति, करुणक्रन्दनं करोति। तस्य करुणक्रन्दने करुणरसस्य प्रवाहः कालिदासेन अत्यन्तमेव मार्मिकरूपेण तत्र प्रवाहितः।
कुमारसम्भवेऽपि रतिविलापस्य प्रसङ्गः अत्यन्तमेव कारुणिकः प्रसङ्गः वर्तते। कामदेवस्य निधने सञ्जाते रति विलपति, तथैव अत्र इन्दुमत्याः निधने सञ्जाते अजः विलपति। अत्यन्तमेव करुणायाः कीदृशः कविः कालिदासः वर्तते। असौ केवलं शृङ्गारस्य कविः न वर्तते, भारतस्य यद् भव्यं भूतं भविष्यं वर्तते तत्सर्वं तेन वर्णितं। सर्वे रसाः तस्य काव्ये सन्ति, केवलं शृङ्गारी कविः असौ नैव वर्तते। एतादृशं रघुवंशमहाकाव्यं तस्य वर्तते। कालिदासानन्तरं महाकविः अश्वघोषः प्रथमे शतके फर्स्ट सेञ्चुरी एडी इति समये असौ प्रादुर्भूतः। असौ बुद्धस्य भक्तः आसीत्, बौद्धमतानुयायी कविरासीत्। संस्कृतमहाकाव्य परम्परा तादृशी सम्पन्ना वर्तते। अत्र न केवलं सनातनपरम्परायाः हिन्दूधर्मपरम्परायाः महाकवयः संस्कृते लेखनीं चालितवन्तः, अपि तु बौद्धदर्शनधर्मपरम्परायाः कवयोऽपि महाकाव्यानि अत्र अरचयन्। जैनधर्मदर्शनपरम्परायाः अपि सहस्रशः महाकवयः महाकाव्यानि संस्कृते प्रणीतवन्तः। एतादृशी महती महाकाव्यपरम्परा संस्कृतमहाकाव्यस्य वर्तते। अश्वघोषेण प्रथमशतके द्वे महाकाव्ये प्रणीते, बुद्धचरितं सौन्दरनन्दं च। बुद्धचरिते 28 सर्गेषु 28 कैंटोस् 28 सर्गेषु बुद्धस्य जन्मतः प्रभृति महाप्रयाणं यावत् महापरिनिर्वाणं यावत् समग्रं चरित्रं तेन वर्णितं। दुर्भाग्यवशात् संस्कृते 28 सर्गेभ्यः अस्य केवलं 14 सर्गाः एव प्राप्यन्ते। अत्यन्तं प्रसादगुणसम्पन्नं सरलं धाराप्रवाह शैल्या विरचितं ललितं महाकाव्यं बुद्धचरितं वर्तते। सौन्दरनन्द महाकाव्यमपि तत्र बौद्धधर्मदर्शनस्य प्रचाराय अश्वघोषेण प्रणीतम्। अश्वघोषस्य काव्यविशेषता अश्वघोषप्रणीत काव्यानाम् इयं विशेषता वर्तते यत् शान्तरसप्रधानानि सर्वाणि काव्यानि तस्य सन्ति। अन्यान्यपि काव्यानि तेन लिखितं। बहु प्रचुरं साहित्यम् अश्वघोषस्य वर्तते। महाकाव्ये तस्य द्वे वर्तेते। द्वितीयं महाकाव्यं सौन्दरनन्द महाकाव्यम्। अत्र सुन्दरी नन्दयोः प्रणयस्य कथा वर्तते, किन्तु नन्दः बुद्धस्य सिद्धार्थस्य असौ भ्राता आसीत्। स बौद्धधर्मे दीक्षितः कथं बभूव, कथं च बुद्धत्वं प्राप्तवान् इति अत्र चित्रणं कालिदासेन कृतम्। अष्टादश सर्गाः अत्र सन्ति, 18 कैंटोस्। तत्र शृङ्गारस्यापि उद्रेकः अत्र सञ्जातः। नन्दस्य प्रणयलीला सुन्दर्या सह रमणीयं वर्णिताः सन्ति। अनन्तरं भगवतो बुद्धस्य दर्शनं कृत्वा असौ नन्दः सङ्घे दीक्षितः भवेयं वा न भवेयम् इति द्वन्द्वग्रस्तः जायते। तस्य मनोवैज्ञानिकरूपेण तस्य द्वन्द्वस्य चित्रणं महाकविना अत्र मार्मिकतया अस्मिन् महाकाव्ये विहितम्। तं गौरवं बुद्धगतं चकर्ष, भार्यानुरागः पुनराचकर्ष। सो निश्चयान् नापि ययौ न तस्थौ, तरंस्तरङ्गेष्विव राजहंसः। यथा कश्चन राजहंसः तरङ्गेषु तरन् क्वचित् इतः गच्छति क्वचित् ततः गच्छति, तथा एव असौ नन्दः संशयदोलाधिरूढः क्वचित् सुन्दरीं प्रति आकृष्टो भवति, क्वचित् च बुद्धं प्रति आकृष्टो भवति इति एतादृशः मनोवैज्ञानिक अन्तर्द्वन्द्वः नन्दस्य अत्र चित्रितः। अन्ततः बुद्धस्यैव सन्देशं स्वीकृत्य नन्दः तत्र संघं शरणं गच्छामि, बुद्धं शरणं गच्छामि, धम्मं शरणं गच्छामि इति वचनं स्वीकृत्य तत्र प्रव्रज्यां स्वीकरोति, मुक्तश्च भवति इति कथावस्तु अत्र प्रपञ्चितम्। अश्वघोषानन्तरं भर्तृमेण्ठेन मेण्ठकविना हयग्रीववध महाकाव्यं प्रणीतमासीत्। अत्यन्तमेव उत्कृष्टं महाकाव्यं
इदम् आसीत् अस्य उद्धरणानि प्राप्यन्ते संस्कृतस्य आचार्य परम्परायाम् अस्य स्मरणं बहुभिः आचार्यैः विधीयते मम्मटेन काव्यप्रकाशे राजशेखरेण वा आनन्दवर्धनेन वा अस्य स्मरणं विधीयते किन्तु एतत् महाकाव्यम् अनुपलब्धं वर्तते। अत्र भगवता विष्णुना हयग्रीवस्य दैत्यस्य वधः कथं कृतः इति पौराणिकं कथावस्तु वर्णितम्। ओजस्वी महाकाव्यं वर्तते, वीररसप्रधानं महाकाव्यम् आसीत् किन्तु नैव प्राप्यते। भर्तृमेण्ठस्य अनन्तरं 6ष्ठे शतके 6th century AD काले भारविणा किरातार्जुनीयं महाकाव्यं प्रणीतम्। असौ भारविः संस्कृतमहाकविषु कालिदासानन्तरं संस्कृतमहाकविपरम्परायाम् असौ अन्यतमः महाकविः कथ्यते। अर्थगौरवम् अस्य काव्यस्य विशेषः कीर्तितः। अर्थस्य गुरुता, उदात्तता, भव्यता अत्यन्तमेव महनीयाः विचाराः भारविणा प्रकटीकृताः। अत्र अर्जुनः तपश्चर्यया भगवन्तं शङ्करं प्रसाद्य पाशुपतम् अस्त्रं प्राप्नोति इति कथावस्तु अत्र वर्णिता। वीररसप्रधानं महाकाव्यम् एतद् वर्तते। क्षत्रियाणां जागरणाय कश्चन सन्देशः, राष्ट्रस्य विकासाय क्षत्रियाः जागरिताः स्युः इति सन्देशः महाकविना भारविणा तस्मिन् काले प्रदत्तः। अतः प्रकर्षाय विधिर्विधेय प्रकर्षतन्त्रा हि रणे जयश्री। प्रकर्ष प्राप्तव्य, उत्कृष्टता प्राप्तव्य, एक्सेलेंस जीवने उत्कर्षः प्रकर्षः प्राप्तव्यः इति सन्देशः अत्र मुहुर्मुहुः प्रदत्तः वर्तते। क्षत्रियाणां जीवनं ओजस्वी भवेत्, तेजस्वी भवेत्, राष्ट्रस्य उद्धाराय ते संकल्पं कुर्वन्तु इति सन्देशम् अत्र भारविः प्रददाति। मदसिक्त मुखैर्मृगाधिपः करिभिर्वर्तयते स्वयं हतैः। लघयन् खलु तेजसा जगन् न महानिच्छति भूति मन्यतः। ये क्षत्रियाः सन्ति ते याचका न भवन्ति। कस्यचिदपि अग्रे ते हस्तं भिक्षुकरूपेण नैव प्रसारयन्ति। तैः जगत् जित्वा स्वकीयः उत्कर्षः प्रमाणीक्रियते। तस्य भारतदेशस्य क्षत्रियाः तादृशाः तेजस्विनः विजयिनः स्युः इति अर्जुनस्य चरित्रेण असौ सन्देशं प्रददाति। एतादृशं महाकाव्यं ज्वलितं न हिरण्यरेतसं चयमास्कन्दति भस्मसात् जनः। ज्वलितं हिरण्यरेतसम् अग्निं कोऽपि नैव आस्कन्दति, ट्रेम्पल्स्। प्रज्वलितम् अग्निम् उपरि कश्चित् पदं नैव निदधाति, किन्तु यद् भस्म भवति तदुपरि पदं निधाय जनाः गच्छन्ति। यदि वयं भस्मीभूताः भवेम, भस्मसदृशाः भवेम, निस्तेजस्काः भवेम, तर्हि आक्रान्तारः अस्मान् स्कन्दयिष्यन्ति, अस्माकं मर्दनं ते करिष्यन्ति, किन्तु अग्निवत् प्रज्वलिताः वयं स्याम इति एतादृशः सन्देशः अर्जुनस्य चरित्रेण भारविः अत्र प्रददाति। भारवेरनन्तरं कुमारदासस्य महाकाव्यं जानकीहरणम् अत्यन्तमेव रमणीयं महाकाव्यं, समग्रं रामायणम् अत्र वर्णितम्। एतादृशं महाकाव्यं जानकीहरणं महाकाव्यं कुमारदासस्य वर्तते। असौ महाकविः कुमारदासः सिंहलदेशोद्भवः, सीलोन् श्रीलङ्कादेशे असौ उत्पन्नः। संस्कृतमहाकाव्यानां रचना केवलं भारतदेशे एव सञ्जाता इति नैव मन्तव्यं। नेपालदेशे बहवः महाकवयः संस्कृतमहाकाव्यानि रचितवन्तः। अन्येषु देशेषु अपि संस्कृतकाव्यानां रचना सञ्जाता। सिंहलदेशे प्रचुरं साहित्यं संस्कृते विलिखितं रचितं। पालिभाषायामपि सिंहलदेशे, तिब्बतदेशे, थाईदेशे, स्यामदेशे, ब्रह्मदेशे, बर्मादेशे संस्कृतसाहित्यं विरचितं, पालिभाषायां साहित्यं विरचितं। संस्कृतमहाकाव्यानां रचना अन्येषु अपि देशेषु सञ्जाता। कुमारदासस्तु 5మే वा 6ष्ठे वा शतके 5th or 6th century काले असौ प्रादुर्भूतः। महाकाव्यं तस्य अनुपमं वर्तते। राजशेखरः 10म शतके महान् आचार्यः प्रादुर्भूतः। तेन लिखितं जानकीहरणं कर्तुं रघुवंशे स्थिते सति कविः कुमारदासश्च रावणश्च यदि क्षमः। रघुवंशे स्थिते सति
जानकी हरणं कर्तुं द्वौ एव समर्थौ अभवताम्, कुमारदासः रावणश्च। अत्र श्लेषालङ्कारेण कुमारदासस्य महिमा वर्णितः। रघुवंश भवा क्षत्रिया यदि सन्ति तर्हि जानक्या हरणं कर्तुं कः प्रभवति? केवलं रावणः एव प्रभवति। रघुवंश महाकाव्यं यदि वर्तते तर्हि जानकी हरणं महाकाव्यं कर्तुं कः प्रभवति? कुमारदासः एव केवलं प्रभवति। एतादृशः अद्वितीयः महाकविः कुमारदासः वर्तते। कुमारदासानन्तरं भट्टिना रावणवध महाकाव्यं रचितं। भट्टी 6 शतके 6th सेञ्चुरी मध्ये सञ्जातः। 22 सर्गाः 22 कैण्टोस् तस्य महाकाव्ये सन्ति। भट्टिकाव्यमपि रावणवध महाकाव्यस्य अपरं नाम वर्तते। भट्टिकाव्यं प्रसिद्धं वर्तते। अस्य महाकाव्यस्य एतद् वैशिष्ट्यं यत् समग्रस्य पाणिनिव्याकरणस्य ज्ञानम् अस्य महाकाव्यस्य अध्ययनेन कर्तुं शक्यते। महाकाव्यं तु सुन्दरं वर्तते, रामायणस्य कथा वर्णिता आद्यन्तं, किन्तु पाणिनेः सूत्राणाम् उदाहरणानि प्रतिश्लोकम् अत्र तथा प्रदत्तानि यत् पाणिनिव्याकरणे अधिकारः प्राप्तुं शक्यते। केवलं भट्टिकाव्यस्य रावणवध महाकाव्यस्य अध्ययनं यदि सम्यक् क्रियते तर्हि पाणिनिव्याकरणोपरि अधिकारः प्राप्तुं शक्यते। एतादृशं विलक्षणं महाकाव्यं भट्टिकाव्यं वर्तते। भट्टिकाव्यं किञ्चित् प्रवर्तकं महाकाव्यं, ट्रेंड सेटर महाकाव्यं वर्तते। अनेन महाकाव्येन शास्त्रकाव्यपरम्परा प्रादुर्भाविता। शास्त्रमपि भवेत्, काव्यसौन्दर्यमपि भवेत्, शास्त्रज्ञानमपि भवेत्, काव्यसौन्दर्यमपि अनुभूयेत इति एतादृशानि काव्यानि महाकाव्यानि वा बहूनि संस्कृते प्रणीतानि भट्टिकाव्यपरम्परायां। भट्टिकाव्यानन्तरं 7th शतके 7th सेञ्चुरी मध्ये महाकविः माघः प्रादुर्भूतः। अयं संस्कृतमहाकविषु सर्वश्रेष्ठ महाकविषु अग्रिमपङ्क्तौ गण्यते महाकविः माघः। शिशुपालवधं महाकाव्यं तेन 20 सर्गेषु प्रणीतम्। अत्र श्रीकृष्णः नायकः वर्तते, शिशुपालः प्रतिनायकः वर्तते। शिशुपालेन श्रीकृष्णस्य युद्धं वर्णितं। महनीयं चरित्रं श्रीकृष्णस्य अत्र वर्णितं। वैष्णवकविः वर्तते। श्रीकृष्णस्य भक्तिभावः अत्र प्रकटीकृतः, किन्तु लोकजीवनं यथा वर्णितं तत्तु विलक्षणं वर्तते। शिशुपालवधे ग्रामजीवनं वर्णितं। समग्रस्य भारतस्य या प्राकृतिकी सुषमा वर्तते सा वर्णिता। नवपलाशपलाशवनं स्फुटपरागपरागतपङ्कजं मृदुलतान्तलतान्तमलोकयत् समनस्सुरभिं सुरभिं सुमनोभरैः इति यमकश्लेषालङ्कारपुरस्सरं वसन्तवर्णनं कृतं। मधुरया मधुमोदितमाधवी मृदुसमद्धिसमयधितमेधया मधुकराङ्गनया मुहुरुन्मदध्वनिभृता निभृताक्षरमुच्चगे। अत्र यादृशं नादसौन्दर्यं वर्तते। केवलं काव्यस्य यदि ललितपाठः क्रियते, मया समयाभावात् द्रुतं पठ्यते, किन्तु यदि सस्वरः पाठः क्रियते तर्हि तादृशः चमत्कारः केवलं काव्यपाठे न भवति यद् सौन्दर्यं प्रस्फुटति इति। एतादृशः महाकविः, सौन्दर्यस्य महाकविः, क्षणे क्षणे यन्नवतामुपेति तदेव रूपं रमणीयतायाः। प्रतिक्षणं नवायमानं भवति, तदेव वास्तविकं सौन्दर्यम्। एतादृशं सौन्दर्यमपि, सौन्दर्यस्य लक्षणमपि माघेन कृतं। तादृशं सौन्दर्यं तेन स्वकीये महाकाव्ये चित्रितं। माघस्य अनन्तरं रावणार्जुनीयं महाकाव्यं भौमककविना विरचितम्। एतद् द्विसन्धानमहाकाव्यं। श्लेष अलङ्कारमाध्यमेन द्वयोः कथावस्तुनोः वर्णनं युगपत् कृतं। 2 stories running simultaneously। रावणस्य कथानकम्, अर्जुनस्यापि कथानकं युगपत् प्रतिश्लोकम् अर्थद्वयं निस्सरति श्लेषालङ्कारेण। एतादृशं विचित्रं महाकाव्यम्। इयमपि काचन परम्परा संस्कृतमहाकाव्येषु प्रचलिता यत् एकस्मिन् महाकाव्ये युगपत् कथात्रयं कथापञ्चकं वा वर्णितं वर्तते। प्रतिश्लोकम् अर्थत्रयम् अर्थपञ्चकं वा निस्सरति इति संस्कृतभाषायाः एतादृश महिमा वर्तते
यद् तत्र एतादृशी अर्थसाधना कवीनां वर्तते यद् बहवः अर्थाः एकस्मिन् श्लोके युगपत् साध्यन्ते। तो एतादृशं 27 सर्गात्मकं 27 कैंटोस् एतादृशं रावणार्जुनीयं महाकाव्यं वर्तते। अनन्तरं बहवः महाकवयः संस्कृतमहाकाव्यपरम्परायां प्रादुर्भूताः। तत्र 50 सर्गेषु 50 कैंटोस् हर विजयं नाम महाकाव्यं रत्नाकरेण प्रणीतम्। रत्नाकरः कश्मीरदेशोद्भवः। इदमपि वैशिष्ट्यं संस्कृतसाहित्यस्य वर्तते यद् अस्मिन् साहित्ये ये महाकवयः रचनां कुर्वन्ति स्म ते देशस्य एकस्मिन् कोणे नैव प्रादुर्भूताः। देशस्य सर्वेषु कोणेषु, सर्वेषु प्रदेशेषु, सर्वेषु स्थलेषु, सर्वेषु कालेषु संस्कृतमहाकवयः प्रादुर्भूताः। कश्मीरे बहवः महाकवयः प्रादुर्भूताः, केरले बहवः महाकवयः, कर्णाटके बहवः महाकवयः, मध्यदेशे अस्माकं मध्यप्रदेशे नैके महाकवयः प्रादुर्भूताः। तो समग्रोऽपि भारतदेशः महाकवीनां जन्मभूमिः वर्तते। कस्मिन् प्रदेशे के महाकवयः प्रादुर्भूताः इति गणयितुं न शक्यते। कश्मीरेषु ये कवयः अभवन् तेषु तत्र 9मे शतके रत्नाकरेण हरविजयः इति महाकाव्यं प्रणीतम्। अत्र अन्धकासुरः प्रतिनायकः वर्तते। अन्धकासुरस्य वधः शङ्करेण कथं विहितः इति अत्र कथावस्तु वर्णितं। किन्तु कश्मीरस्य सुषमा वर्णिता, 6 ऋतवः अत्र वर्णिताः सन्ति। शैवदर्शनम् अत्र अत्यन्तमेव गहनतया गंभीरतया निरूपितं वर्तते। यतोहि कश्मीरदेशे शैवशास्त्रस्य प्रादुर्भावः सञ्जातः। महान्तः चिन्तकाः शैवदर्शनस्य अत्र प्रादुर्भूताः। अतएव अयं रत्नाकरः न केवलं महाकविः अपितु महापण्डितोऽपि वर्तते, दार्शनिकोऽपि वर्तते। तो एते ये कवयः सन्ति ते पण्डितकवयः सन्ति, दार्शनिककवयः सन्ति। तेषां महाकाव्येषु सौन्दर्यं तु वर्तते, रसाः सन्ति, सर्वे रसाः सन्ति, किन्तु ज्ञानं तत्र सन्निधापितं तैः। ज्ञानपरम्परापि भारतदेशस्य या ज्ञानपरम्परा, यानि दर्शनानि तानि सर्वाणि तैः काव्यद्वारेण वर्णितानि। तानि महाकाव्यानि पठित्वा वयं ज्ञानार्जनमपि कुर्मः, काव्यस्य रसास्वादमपि कुर्मः इति एतादृशः महिमा संस्कृतमहाकाव्यपरम्परायाः वर्तते। एतादृशमहाकाव्यपरम्परायाः प्रतिनिधिकविः 9मे शतके रत्नाकरः वर्तते। रत्नाकरानन्तरं कश्मीरे एव शिवस्वामी असौ अपि 9मे शतके 9th सेञ्चुरी मध्ये प्रादुर्भूतः। तेन कप्पिणाभ्युदयः इति महाकाव्यं प्रणीतम्। एतद् बौद्धधर्मदर्शन वर्णनपरकं महाकाव्यं वर्तते। अत्र बुद्धस्य बौद्धसाहित्ये अवदानसाहित्ये किञ्चन कथावस्तु वर्णितं वर्तते यत् कफ्फिणेन राज्ञा प्रसेनजित् राजा जितः, किन्तु धर्मभावेन असौ जितः। न केवलं युद्धे जितः, किन्तु बुद्धस्य सन्देशम् अवलम्ब्य तेन धर्मभावनया अहिंसया तेन असौ राजा जितः इति कथावस्तु अत्र वर्णितं। शान्तरसप्रधानं महाकाव्यम् एतद् वर्तते। एते महाकवयः संस्कृतस्य महाकविः वर्तते, सनातनधर्मपरम्परायाः महाकविः वर्तते शिवस्वामी, शिवस्य उपासकः वर्तते, किन्तु बौद्धधर्मदर्शनस्य महिमानं वर्णयन् असौ महाकाव्यं प्रणयति इति एतादृशी तत्र सर्वधर्मसमन्वय भावना संस्कृतमहाकाव्येषु जागर्ति। अनन्तरं 9मे एव शतके अत्यन्तमेव असाधारणं महाकाव्यं दामोदरकवेः कुट्टनीमतं वर्तते। एतद् अत्यन्तमेव चमत्कारपूर्णं महाकाव्यं वर्तते। अत्र गणिकानां चरित्रं वर्णितं, कुट्टन्याश्चरित्रं वर्णितं। कुट्टनी इति तु वेम्प काचन महिला भवति, गणिका माता भवति। गणिकानां कृते असौ ये नायकाः सन्ति तान् साधयति, आनयति। एतादृशी महिला कुट्टनी भवति। तो कुट्टन्याः सन्देशः अत्र वर्णितः, किन्तु
अस्य महाकाव्यस्य असाधारणं वैशिष्ट्यम् इदं वर्तते यत् एतस्य महाकाव्यस्य पाठेन गणिकाभिः वञ्चितः न भवेत् कदापि कोऽपि जनः। गणिकाः कथं वञ्चयन्ति जनान् इति अत्र व्यङ्ग्यभावेन यथार्थचित्रणद्वारेण वर्णितं। महाकाव्यस्तु अनुपमं वर्तते। भाषायाः किमपि सौष्ठवं लालित्यं दामोदरस्य रचनायां वर्तते। अलमल मालि मृणालैरिति वदति दिवा निशं बाला इति विरण्या वर्णने दामोदरेण कथितं। दामोदरभट्टस्य श्लोकाः काव्यशास्त्रग्रन्थेषु उद्ध्रियन्ते। एतादृशः महिमा अस्य महाकाव्यस्य वर्तते। कश्मीरदेशे रत्नाकरः प्रादुर्भूतः, कश्मीरदेशे शिवस्वामी प्रादुर्भूतः, कश्मीरदेशे दामोदरः प्रादुर्भूतः, कश्मीरदेशे एव अभिनन्दः नवमे शतके रामचरितं नाम महाकाव्यं प्रणीतवान्। ते सर्वे कवयः कश्मीरदेशे प्रादुर्भूताः। अनन्तरं मध्यदेशे लक्ष्मीधरः दशमे शतके असौ चक्रपाणिविजयं महाकाव्यं प्रणीतवान्। अत्यन्तमेव श्रेष्ठं महाकाव्यं चक्रपाणिविजय महाकाव्यं वर्तते। अत्र उषानिरुद्धयोः प्रणयकथा वर्णिता। बाणस्य चरित्रं, बाणासुरस्य चरित्रम् अत्यन्तमेव असाधारणं चरित्रम् अत्र वर्णितं। बाणस्य तपश्चर्या, बाणः कथं शङ्करम् आराधयति, शङ्करः कथं प्रसन्नो भूत्वा वरं तस्मै दातुमिच्छति, किन्तु किमपि वरं नैव कामये, भवतां कृपा एव सदा मयि भवतु इत्येव मम कामितम्, अन्यत् किमपि वरं न इच्छामि इति बाणासुरः कथयति। शङ्करः कथयति यत् सर्वदा आजीवनं तव रक्षामहं करिष्यामि इति, मम अभयप्रदानं भवतु त्वत्कृते। बाणासुरः त्रिलोकीं जयति इति तादृशः तस्य उत्कर्षः वर्णितः। तस्य कन्या वर्तते उषा, सा स्वप्ने अनिरुद्धं पश्यति। अनिरुद्धस्तु पौत्रः वर्तते भगवतः श्रीकृष्णस्य पुत्रः प्रद्युम्नः, प्रद्युम्नस्य पुत्रः अनिरुद्धः। सा उषा स्वप्ने अनिरुद्धं पश्यति, किन्तु नाम न जानाति। कोऽयं युवको मया स्वप्ने दृष्टः, स्वप्ने एव दृष्ट्वा प्रेमातुरा भवति, मदनातुरा भवति इति विचित्रं कथावस्तु अत्र वर्णितम्। अनन्तरं तस्याः सखी चित्रलेखा अनिरुद्धस्य अपहरणं कृत्वा उषायाः समक्षं तं स्थापयति इति। स्त्रियाः काचन एतादृशः महिमा अत्र वर्णितः यत् स्त्री अपहरणं करोति पुरुषस्य, अनिरुद्धस्य। सोऽपि अनिरुद्धः कीदृशः नायकः यत् श्रीकृष्णस्य, भगवतः श्रीकृष्णस्य पौत्रः वर्तते। तस्यापि अपहरणं कर्तुम् असौ समर्था भवति चित्रलेखा, एका महिला। यतोहि तस्याः सखी अत्यन्तमेव व्यथातुरा वर्तते, व्यथिता वर्तते, विरव्यथिता वर्तते। तो तस्याः मनोरक्षणाय, तस्याः सान्त्वनाय असौ चित्रलेखा अनिरुद्धम् अपहरति। उभयोः प्रेमविवाहः, गान्धर्वविवाहः सञ्जायते। अनन्तरं च बाणासुरः कश्चन युवकः मम अन्तःपुरे प्रविष्टः, मम कन्याम् असौ स्पृष्टवान् इति ज्ञात्वा अनिरुद्धं कारागारे निक्षिपति। अनन्तरं श्रीकृष्णः तस्य बाणासुरपुरीम् आक्रामति। तेन शङ्करेण सह युद्धं सञ्जायते श्रीकृष्णस्य इति अद्भुतं कथावस्तु अत्र चित्रितम्। अनन्तरं ब्रह्मा उभौ प्रसादयति यद् उभौ अपि भगवन्तौ युवयोः युद्धं नैव उचितं, बाणासुरोऽपि जीवतु, शङ्करोऽपि स्वकीयम् अस्त्रं संहरतु, श्रीकृष्णोऽपि स्वकीयम् अस्त्रं संहरतु इति शान्तिस्थापनया महाकाव्यस्य अवसानं भवति। रमणीयं महाकाव्यं वर्तते। वर्णनानि अत्यन्तमेव रमणीयानि। महाकाव्यसाहित्यस्य एतद् वैशिष्ट्यं वर्तते यत् समग्रस्य देशस्य भारतवसुन्धरायाः सौन्दर्यम् अत्र चित्रितं भवति। सरित्सागराणां, गिरीणां, भारतदेशस्य नदीनां वर्णनम् अत्र भवति इति महाकाव्ये सर्वाङ्गीणं जीवनं निरूपितं भवति। भारतदेशस्य सौन्दर्यं, जीवनं, भारतीयजीवनम् अत्र चित्रितं भवति। एतादृशं महाकाव्यं भट्टलक्ष्मीधरस्य वर्तते चक्रपाणिविजय महाकाव्यं। समयाभावात् अत्यन्तं संक्षेपेण चर्चां करोति अयं जनः, करोमि अहं। क्षेवेन्द्रस्य दशावतारचरितं, बृहत्कथा मञ्जरी, रामायण मञ्जरी, भारत मञ्जरी, अवदानकल्पलता इति 5 प्रबन्धकाव्यानि महाकाव्यतुल्यानि
तस्य सन्ति। क्षेमेन्द्रोऽपि महाकविः वर्तते दशमशतके। दशावचरित महाकाव्यं तु अत्यन्तमेव सम्पन्नं समृद्धं महाकाव्यं तस्य वर्तते। तत्र विष्णोः 10 अवताराः वर्णिताः सन्ति। मंखः वर्तते 12 शतकभवः, कश्मीर देशोत्पन्नः महाकविः। श्रीकण्ठचरितं महाकाव्यं तस्य वर्तते। तत्र त्रिपुरासुरवध कथा 25 सर्गेषु वर्णिता वर्तते। अनन्तरं संस्कृतमहाकाव्येषु सर्वप्रसिद्धं नैषधचरितमहाकाव्यं वर्तते। अस्य प्रणेता वर्तते महाकविः श्रीहर्षः। अयं कान्यकुब्जनगरे जयचन्द्रस्य सभायां मुख्यः कविः आसीत्। अत्यन्तमेव महान् दार्शनिकः, महापण्डितः, महाकविश्च नैषधकारः श्रीहर्षः आसीत्। नैषधं विद्वदौषधम्। विदुषां कृते, पंडितानां कृते औषधतुल्यं नैषधमहाकाव्यं तस्य वर्तते। उदिते नैषधे काव्ये को माघः को च भारविः इति पंडितेषु अयम् आभाणकः, इयं सूक्तिः प्रसिद्धा वर्तते। तावत् भारवेर्भाति यावन् माघस्य नोदयः। भारवे भा आभा ज्योति तावदेव प्रकाशते यावत् माघस्य उदयः न संजायते। माघः प्रादुर्भूतः तदानीं भारवे आभा मन्दीभूता। उदिते नैषधे काव्ये को माघः को च भारविः। यदा नैषधकाव्यं यदा रचितं तदा माघ भारवी माघयोः महाकाव्ये तदा अपाकृते इति काचन विकास परंपरा अस्माकं पंडित परिषदि संस्कृतमहाकाव्यानां वर्ण्यते। एतत् नैषधमहाकाव्यं दमयन्ती नलयोः प्रेमकथां वर्णयति। अत्र शृङ्गारः रसः वर्तते, किन्तु दार्शनिकः कविरयं वर्तते। प्रतिपद्यं तेन अर्थानां तादृशी छटा सन्निधापिता, ज्ञानस्य कोशः प्रतिपद्यं तेन तथा स्थापितः, येन नैषधं पठित्वा कोऽपि जनः पण्डितः भवति। विस्तरेण वर्णनं नैव करोमि। जैन महाकाव्यानां महती परंपरा वर्तते। शतशो महाकाव्यानि जैन महाकविभिः संस्कृते तीर्थंकराणां चरित्राणि वर्णयद्भिः तत्र प्रणीतानि। तत्र प्रमुखानां महाकाव्यानां केवलं नामानि गणयामि। असग महाकविना दशमशतके वर्धमानचरित्रं नाम महाकाव्यं प्रणीतं। महासेन सूरिणा प्रद्युम्नचरितं नाम महाकाव्यं प्रणीतम्। असौ मुञ्जस्य समकालिकः यः पितृव्यः आसीत् धारानरेशस्य भोजस्य मुञ्जस्य समकालिकः आसीत् महासेन सूरिः। तेन प्रद्युम्नचरितं महाकाव्यं प्रणीतं। वादिराज महाकविना यशोधरचरितं 12 शतके प्रणीतं। वादिसिंहसूरिणा क्षत्रचूडामणि महाकाव्यं प्रणीतं। धर्मशर्माभ्युदय महाकाव्यं महाकविना हरिचन्द्रेण प्रणीतम्। एतद् रमणीयं महाकाव्यं वर्तते। प्रत्येकं महाकाव्यं सरस्वत्याः कण्ठे मुक्तायमानं वर्तते। वस्तुतः एतादृशं काव्यसौन्दर्यं, काव्यनैपुणी सर्वेषु एतेषु महाकाव्येषु वर्तते, यत् केवलम् अध्ययनेन पठनेनैव ज्ञातुं शक्यते। अहं केवलं नामानि इदानीं पठामि, यतोहि समयाभावः वर्तते। भद्रसूरिणा शान्तिनाथचरित्रं वर्णितं। जम्बूस्वामिना राजमल्लेन जम्बूस्वामिचरित्रं महाकाव्यं प्रणीतं। राजमल्लः अक्बरस्य समकालिकः। अक्बरस्य शासनकाले संस्कृते प्रचुरं साहित्यं निर्मितम्। अक्बरस्य आश्रयेऽपि बहवः संस्कृतपण्डिताः, संस्कृतमहाकवयः तत्र काव्यानि प्रणीतवन्तः। तस्मिन्नेव अक्बरस्यैव शासनकाले देवविमलसूरिणा हीरसौभाग्यं महाकाव्यं प्रणीतम्। एतेषु सर्वेषु महाकाव्येषु तीर्थंकराणां चरित्रं वर्णितम् अथवा जैनसूरीणां वर्णनं नायकतया विहितं वर्तते। इदानीं नाम्नामपि गणनायाः कालः नास्ति। केचन अत्यन्तमेव श्रेष्ठाः महाकवयः नवम-दशमशतकयोरनन्तरं एकविंशशतकं यावत् प्रादुर्भूताः। संस्कृते महाकाव्यानां रचना 20 शतके 20th सेञ्चुरी मध्ये, 21 शतक मध्येपि तथैव संजायते। निरन्तर्यं वर्तते, कण्टिन्यूटी वर्तते। संस्कृतं मृतम् इति तु न मन्तव्यम्। महाकाव्यानि इदानीमपि तथैव अत्यन्तमेव रमणीयानि महाकाव्यानि प्रणीयन्ते।
दशमशतकानन्तरं ये ये महाकवयः प्रादुर्भूताः तेषाम् इदानीं केवलं चर्चां करोमि। वस्तुपालेन 12 शतके नरनारायणानन्द महाकाव्यं प्रणीतम्। अस्मिन् महाकाव्ये 16 सर्गेषु नरनारायणयोः चरित्रं वर्णितं। नरस्य अवतारभूतः वर्तते अर्जुनः, नारायणस्य अवतारभूतः भगवान् श्रीकृष्णः। अर्जुनेन सुभद्राया हरणं कृत्वा सुभद्रया विवाहः कृतः इत्यपि कथा वस्तु अत्र वर्णितम्। शृङ्गाररसः वीररसः युगपद् अत्र प्रवहति। वेङ्कटनाथो महाकवि महान् दार्शनिकश्च वर्तते। तस्य श्रीकृष्णचरितवर्णनपरकं महाकाव्यं 12 शतके यादवाभ्युदय महाकाव्यं वर्तते। 14 शतके अमरचन्द्रसूरिः बालभारतं नाम महाकाव्यं प्रणीतवान्। तत्र समग्रस्य महाभारतस्य कथा अत्यन्तमेव रमणीयतया वर्णिता। अनेन अमरचन्द्रसूरिणा पद्मानन्द महाकाव्यम् अपि प्रणीतं। तत्र 29 तीर्थङ्कराणां चरित्रं वर्णितम्। एक एव महाकविः महाभारतम् आश्रित्यापि अस्माकं या सनातनधर्मपरम्परा वर्तते ताम् आश्रित्य बालभारतं नाम महाकाव्यं रचयति। स एव महाकविः, यतोहि असौ जैनसूरिः वर्तते। अमरचन्द्रस्तु जैनमुनिः वर्तते। तेन पद्मानन्द महाकाव्ये 29 तीर्थङ्कराणां वर्णनं कृतम्। एतादृशी धर्मसमन्वय भावना अस्माकं महाकाव्ये परम्परायां वर्तते। 14 शतके महापण्डितः महान् टीकाकारः मल्लिनाथः प्रादुर्भूतः। असौ तस्य टीका अत्यन्तमेव उपादेया भवन्ति। कालिदासे माघे भारवौ नैषधे तस्य या टीकाः सन्ति तानि पठित्वैव काव्यस्य स्वारस्यम् उन्मीलितं भवति। ताः टीकाः पठित्वा असौ महाकविरपि आसीत्। तेन रघुवरचरितं नाम महाकाव्यं 17 कैंटोस् 17 सर्गेषु तेन प्रणीतम्। 14 शतके वामनभट्ट बाणः महाकवि प्रादुर्भूतः। तेन पार्वती परिणयः इति महाकाव्यं प्रणीतम्। अनन्तरं 15 शतके 16 शतके 17 शतके बहवः महाकवयः बहूनि महाकाव्यानि रचितवन्तः। प्रतापराजेन रघुवंश महाकाव्यं प्रणीतं। श्रीकृष्ण विलासः इति महाकाव्यं सुकुमार कविना प्रणीतम्। अयं कवि केरलदेशोद्भवः। कालिदासतुल्यः अयं मन्यते। कालिदास सदृशी अस्य काव्यकला। वादिराज कविना 16 शतके रुक्मिणीश विजय महाकाव्यं प्रणीतम्। अनन्तरं 16 शतके चैतन्य महाप्रभोः प्रादुर्भावः सञ्जातः। तो चैतन्य चरित परकं साहित्यं संस्कृते प्रचुर मात्रायां लिखितं। तत्र मुरारी कवेः अयं मुरारी कविः अन्यः वर्तते। मुरारी नाटककारः कश्चन अन्यः वर्तते। 16 शतके मुरारी कविना श्रीकृष्ण चैतन्य चरितामृतं नाम महाकाव्यं प्रणीतम्। अयं मुरारी कविः चैतन्यस्य महाप्रभोः समकालिकः वर्तते। तस्य शिष्यः वर्तते। साक्षात् तस्य सर्वं जीवनं दृष्टवान्। तो यथा दृष्टं प्रत्यक्षं यथा चैतन्यस्य जीवनं तेन दृष्टं तथा तेन वर्णितं। चैतन्य चरितामृत श्रीकृष्ण चैतन्य चरितामृत महाकाव्ये। तथैव चैतन्य चरितामृतं कवि कर्णपूरस्य वर्तते। कवि कर्णपूरोऽपि चैतन्यस्य महाप्रभोः शिष्यः। सोऽपि यथा दृष्टं चैतन्य चरितं स्वकीय महाकाव्ये वर्णयति। कवि कर्णपूरस्य पारिजातहरणमपि महाकाव्यम् अन्यद् महाकाव्यं वर्तते। तत्र श्रीकृष्णेन तत्र कथं स्वर्गात् पारिजात वृक्षः आनीतः इति कथा वस्तु वर्णितम्। अनन्तरं 16 17 शतके ये महाकवयः सञ्जाताः तेषां नामानि पठामि। श्रीनिवास दीक्षितः रुक्मिणी कल्याणं नाम महाकाव्यं प्रणीतवान्। रामभद्र दीक्षितः अत्यन्तं श्रेष्ठः महाकविः वर्तते। तेन पतञ्जलि चरितं महाकाव्यं प्रणीतं। पतञ्जलि या महान् वैयाकरणः महान् दार्शनिकः योगसूत्र प्रणेता महांश्च वेद्यः प्रादुर्भूतः 2 शतके ईसा पूर्वं 2nd सेञ्चुरी BC मध्ये। तस्य पतञ्जलेः इदानीं महात्म्यं वर्तते। पातञ्जलि योगः सर्वत्र जेगीयते। जयः तस्य कीर्त्यते। तस्य चरित्रं रामभद्र दीक्षितेन महाकविना पतञ्जलि चरित महाकाव्ये वर्णितं। 17 शतके हलधर मिश्रेण वसन्तोत्सव महाकाव्यं। मधुरवाणी काचन महाकवि
महिला कविः प्रादुर्भूता सप्तदशे शतके तंजोर राज्ये। तेन तया रामायण महाकाव्यं प्रणीतं। श्रीनिवास कविना भूवराह विजयं महाकाव्यं तत्र वराहावतारः वर्णितः। रामपाणिवादः अष्टादशे शतके महान् कविः प्रादुर्भूतः। तस्य महाकाव्यद्वयं वर्तते। असौ केरले प्रादुर्भूतः रामपाणिवादः, केरलदेशीयः वर्तते। तस्य राघवीयं 20 सर्गात्मकं महाकाव्यं वर्तते। विष्णुविलास महाकाव्यं भागवत महापुराणाश्रितं विष्णुविलास महाकाव्यं रामपाणिवादस्य वर्तते। तस्मिन् महाकाव्ये तेन विष्णोः 9 अवताराः वर्णिताः। कालिदास सदृशः महाकविः अयं रामपाणिवादः वर्तते। तादृशी एव रमणीया तस्य शैली, तादृश्यः कल्पनाः तस्य सन्ति। अष्टादशे शतके मध्यदेशे रूपनाथ झा नामकः कविः प्रादुर्भूतः। तस्य रामविजयं महाकाव्यं वर्तते। गणेश वंश वर्णनं नाम महाकाव्यं तस्य ऐतिहासिकं महाकाव्यं वर्तते। ऊनविंश शतके सीताराम भट्ट पर्वणिकरः महाकविः प्रादुर्भूतः। तस्य लघुकाव्यं राघवचरितं महाकाव्यं च महाकाव्यद्वयं तस्य वर्तते। एवमेव संधानकाव्यपरम्परा चतुर्दश शतकात् 20 शतकं यावत् प्रचलति। यादृशी संधान महाकाव्य परंपरा द्व्यर्थक महाकाव्यानां, तीर्थक महाकाव्यानां, पंचार्थक महाकाव्यानामपि प्रणयनं संस्कृत साहित्ये जातम्। इदानीं समयाभावात् तेषां नामान्यपि परिहरामि। ऊनविंश शतके बहूनि महाकाव्यानि संस्कृते 19th सेञ्चुरी मध्ये प्रणीतानि। तत् उर्वीदत्तशास्त्रिणा एड्वर्ड् वंश महाकाव्यम् इति कोरण्डानाम् आङ्ग्लदेशजानां वर्णनं कृतवता। तेन एड्वर्ड् वंश महाकाव्यं प्रणीतं। सुल्तान जहाँ विनोद महाकाव्यं भूपाल देशे ये मुस्लिम शासकाः अभवन् तेषां चरित्राणि वर्णयता तेन उर्वीदत्त शास्त्रिणा महाकाव्यद्वयं प्रणीतम्। एवमेव आङ्ग्लोदयं महाकाव्यं 20 शतके राजराजवर्मणा प्रणीतं। तत्र ईस्ट इंडिया कंपनी कथं शासनं स्थापयामास भारतदेशे, एते वञ्चकाः आसन्, वणिजः आसन्, ते कथं वञ्चयित्वा वञ्चनां कृत्वा स्वकीयं शासनम् अस्माकं देशे स्थापितः इति कथावस्तु अत्र आङ्ग्लोदय महाकाव्ये तेन राजराजवर्मणा प्रणीतम्। अत्यन्तमेव सम्पन्नं महाकाव्यम् एतद् वर्तते। 20 शतके बहवः महाकवयः प्रादुर्भूताः। तत्र अन्नदाचरणेन सीताभ्युदय महाकाव्यं, महाप्रस्थानं महाकाव्यम् इति रामायण महाभारतयोः कथावस्तु आदाय महाकाव्यद्वयं तेन प्रणीतं। रेवाप्रसाद द्विवेदी अत्यन्तमेव श्रेष्ठः कविः 20 शतकस्य वर्तते। तस्य 3 महाकाव्यानि सन्ति। उत्तरसीताचरितं, स्वातन्त्र्यसम्भवं महाकाव्यं, कुमारविजयं महाकाव्यं च। अयम् अस्माकं राष्ट्रकविः वर्तते। 3 महाकाव्येषु राष्ट्रभावना तस्य तरंगिता तरलायिता वर्तते। सीतायाः यादृशम् उदात्तं चरित्रं तेन उत्तरसीताचरित्रे वर्णितं। राष्ट्रस्य कल्याणाय स्वयं वनवासं व्रतवती सीता इति एतादृशं भव्यं चरित्रं सीतायाः तेन वर्णितं। तपश्चर्या सीतायाः अत्यन्तमेव महिममय शैल्या रेवाप्रसाद द्विवेदिना अस्मिन् महाकाव्ये तस्याः सीतायाः भगवत्याः वर्णिता। स्वातन्त्र्योद्भव महाकाव्यं किमपि अद्भुतं महाकाव्यं वर्तते। तत्र वैदिककालादारभ्य 20 शतकं 21 शतकं यावच्च भारतस्य समग्रः इतिहासः कवित्वशैल्या काव्यशैल्या रमणीयं वर्णितः इति 80 सर्गाः अस्मिन् महाकाव्ये सन्ति। विराट् महाकाव्यम् एतादृशं महाकाव्यम् एतद् महाकाव्यं वर्तते। कुमारविजये महाकाव्ये रेवाप्रसाद द्विवेदिना कालिदासस्य कुमारसम्भवम् उपजीव्य कुमारस्य चरित्रं, कार्तिकेयस्य चरित्रं वर्णितं। 20 शतके विवेकानन्दम् आश्रित्य बहूनि महाकाव्यानि, विवेकानन्दचरित्रं वर्तते त्र्यम्बक भण्डारकरस्य, अन्येषामपि विवेकानन्दचरितानि महाकाव्यानि सन्ति। गान्धिनम् आश्रित्य बहूनि महाकाव्यानि 20 शतके संस्कृतमहाकविभिः प्रणीतानि। तत्र क्षमादेव्या प्रणीता सत्याग्रहगीता काचन अद्भुतं महाकाव्यं किञ्चन वर्तते।
ट्रेंड सेटर तत्र नवप्रवृत्तिजनकम् एतन् महाकाव्यं वस्तुतः वर्तते। तत्र नवयुगस्य कृते नवीना गीता सत्याग्रह गीता महाकाव्यद्वारेण क्षमादेव्या तत्र प्रणीता। सत्याग्रह गीता, उत्तर सत्याग्रह गीता, उत्तर जय सत्याग्रह गीता इति त्रीणि महाकाव्यानि क्षमादेव्या सन्ति। महात्मा गान्धिनश्चरित्रम् आदाय सम्पूर्णं गान्धिनश्चरित्रं तेन वर्णितम्। अनन्तरं स्वामिना भगवदाचार्यस्यापि भारत पारिजातापहारः पारिजातसौरभम् इति त्रीणि महाकाव्यानि केवलं गान्धेश्चरित्रम् आदाय तेन भगवताचार्येण प्रणीतानि। अन्यैरपि महात्मनः गान्धिनश्चरित्रम् आदाय महाकाव्यानि प्रणीतानि। जवाहरलाल नेहरूश्चरित्रम् आदाय महाकाव्यानि तत् संस्कृते सन्ति। ब्रह्मानन्दशुक्लस्य नेहरूचरितं महाकाव्यं वर्तते। राजेन्द्रमिश्रस्य अत्यन्तं रमणीयानि महाकाव्यानि सन्ति। महाकाव्यद्वयं वस्तुतः तस्य वर्तते। जानकीजीवनं, सीतायाश्चरित्रं तत्र वर्णितं, वामनचरितं, वामनावतारस्तत्र वर्णितः। 21 बहूनि महाकाव्यानि प्रणीतानि सन्ति। ममैव महाकाव्यद्वयं वर्तते। अनेन जनेन प्रणीतं, मया प्रणीतं महाकाव्यद्वयं वर्तते। तत्र सौभाग्यनूपुरं महाकाव्यं बृहत्कायं महाकाव्यं वर्तते 40 सर्गात्मकं 40 कैंटोस्। तत्र तमिल महाकाव्ये शिलप्पदिकारम् इति महाकाव्ये यत् अत्यन्तमेव मनोहारी कथावस्तु वर्तते तत् कथावस्तु आदाय एतत् महाकाव्यं मया प्रणीतं। द्वितीयं महाकाव्यं मम वाल्मीकिचरितं वर्तते, तदपि 40 सर्गात्मकं। तत्र महाकवेः आदिकवेः ऋषेः वाल्मीकेश्चरित्रं वर्णितम्। 21 शतके एवमेव बहूनि महाकाव्यानि। वाल्मीकिचरितं रहस्यविहारी द्विवेदिनो वर्तते, अभिराजचरित्रं वर्तते अरविन्दतिवारिणः, अन्येषामपि महाकाव्यानि सन्ति। एतादृशी संस्कृतमहाकाव्यस्य यात्रा वर्तते। वस्तुतः वैदिककालादारभ्य 21 शतकस्य अयं यः वर्षः वर्तते 2021 एतावत् पर्यन्तं संस्कृतमहाकाव्यस्य यात्रा अनवरतं प्रचलन्ती वर्तते, अनवरतं विकसनशीला वर्तते। ऋग्वेदेपि महाकाव्यबीजानि सन्ति। तत्र इन्द्रस्य चरित्रं यथा ऋग्वेदे वर्णितं तत् महाकाव्यायमानं तत्र वर्णितं। दाशराजयुद्धं तत्र ऋग्वेदे यथा वर्णितं तत्रापि महाकाव्यस्य मूलं रूपं किञ्चित् प्राप्यते। तो ऋग्वेदात् ऋग्वेदस्तु विश्वसाहित्यस्य प्राचीनतमः ग्रन्थः। कियान् प्राचीनः इति वक्तुमेव न शक्यते। पृथिव्यां तादृशी शक्तिरेव नास्ति यत् ऋग्वेदस्य कालनिर्णयं सा कुर्यात्। ऋग्वेदः ईसातः 10,000 वर्षाणि प्राग् विरचितः स्यात्, संकलितः स्यात्, 5,000 वर्षाणि प्राक् संकलितः स्यात् इति वक्तुं न शक्यते। तावान् प्राचीनः ग्रन्थः ऋग्वेदः वर्तते। ओल्डेस्ट बुक ऑफ वर्ल्ड लाइब्रेरी इति प्राचीनतमः ग्रन्थः विश्वसाहित्यस्य सः वर्तते। तो ततः प्रारभ्य संस्कृतमहाकाव्यस्य अनवरतं या विकासयात्रा वर्तते सा 21 शतकं यावत् अप टू 21st सेंचुरी तथैव विकसनशीला वर्तते। नाना प्रयोगाः तत्र संजाताः, नाना कथावस्तूनां तत्र समाधानं कृतं। समसामयिक वस्तु आदाय अपि कंटेम्पररी थीम्स आदाय अपि संस्कृत महाकाव्यानि रचितानि। ऐतिहासिक महाकाव्यानां तु महती परंपरा सा तु मया त्यक्ता। यतोहि केवलम् ऐतिहासिक महाकाव्यानामेव यदि चर्चा क्रियते तर्हि 10 होरापर्यन्तं चर्चा प्रचलिता स्यात्। तत्र नवसाहसाङ्कचरितं 9म शतके प्रणीतं। कर्णस्य राजतरङ्गिणी ऐतिहासिकं महाकाव्यं वर्तते। कश्चन मानदण्डः ऐतिहासिक महाकाव्यस्य हिस्टोरिकल एपिक इत्यस्य कर्णस्य राजतरङ्गिण्या स्थापितः। एतादृशं महाकाव्यं 11 शतके 12 शतके प्रणीतः। तेन काचन परंपरा राजतरङ्गिणी महाकाव्यानां प्रचलिता संस्कृत काव्य परंपरायाम्। अन्यानि अपि महाकाव्यानि ऐतिहासिक महाकाव्यानि बहूनि संस्कृते प्रणीतानि। बिल्लणस्य विक्रमाङ्कदेव चरित महाकाव्यं वर्तते। कालिदास तुल्य महाकविः बिल्लणः वर्तते 12 शतके। तेन चालुक्यराजस्य
विक्रमषष्ठस्य चरित्रं वर्णयता विक्रमाङ्कदेवचरित्रं तेन प्रणीतं। कश्मीरदेशोद्भवः कविः, किन्तु कर्णाटके गत्वा कर्णाटराज्ञः चालुक्यनरेशस्य विक्रमषष्ठस्य चरित्रं वर्णयति। ऐतिहासिक्यः घटनाः, साक्षात् दृष्टा घटनाः तत्र वर्णयति। एवमेव अन्यान्यपि बहूनि महाकाव्यानि, विंशशतकं यावत् सहस्रशो महाकाव्यानि, ऐतिहासिक महाकाव्यानि संस्कृते प्रणीतानि। तेषाम् अस्माकम् इतिहासज्ञानाय उपयोगोऽपि न क्रियते। मुस्लिमानां शासनकाले, अक्बरस्य शासनकाले, औरङ्गजेबस्य शासनकाले, जहाङ्गीरस्य शासनकाले इतिहासं वर्णयद्भिः संस्कृतमहाकविभिः ऐतिहासिकमहाकाव्यानि बहूनि प्रणीतानि। तो तेषां तत्र उपेक्षा अस्माभिः तथा क्रियते यद् अस्माकम् इतिहासस्यापि ज्ञानं तेषां महाकाव्यानाम् अध्ययनेन यथा कर्तुं शक्यते तथा अस्माभिः न क्रियते। काव्यसमृद्धिस्तु तत्र वर्तते एव। अतएव संस्कृतमहाकाव्ये सामाजिकं वस्तु वर्तते, समसामयिकं वस्तु वर्तते, धार्मिकं पौराणिकं विषयवस्तु आदाय बहूनि महाकाव्यानि, शतशः सहस्रशो महाकाव्यानि सन्ति। भारतीयस्य इतिहासम् आदाय बहूनि महाकाव्यानि, शतशो महाकाव्यानि सन्ति। एतादृशः महिमा संस्कृतमहाकाव्यस्य वर्तते। समयाभावात् अत्रैव मया विरम्यते। भूयो भूयो धन्यवादाः।